हाँ। तर्हि सरोजा भगिनी, भवती प्रथमं श्लोकं वदति वा? पठामि संस्कृतं नित्यम्। पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरम्। सम्यक्। शीतल भगिनी, भवती द्वितीयश्लोकं जानाति वा? संस्कृतस्य प्रसाराय। आम् आं महोदय। वदतु। संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहं। संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरम्। विजया भगिनी, भवती तृतीयं श्लोकं जानाति वा? संस्कृतस्य कृते जीवन। म्यूट् मध्ये अस्ति भगिनी। विजया भगिनी, भवती म्यूट् मध्ये अस्ति। म्यूट्, अन्म्यूट् करोतु। आं महोदय। किं तृतीयश्लोकः संस्कृतस्य कृते जीवन। जानाति चेत् वदतु। संस्कृतस्य कृते जीवन संस्कृतस्य कृते यजन् आत्मानमाहुतं मन्ये वन्दे संस्कृतमातरम्। सम्यक्। ज्योति, भवती चतुर्थं श्लोकं वदति वा? हिंदू धर्मं समाजं च पवित्रां संस्कृतिं तथा संरक्षण कुर्याम विश्वं शान्ति समन्वितम्। सम्यक्। संरक्ष्य ननु कुर्याम विश्वं शान्ति समन्वितं। सम्यक्। तर्हि वयं तत्र गतसप्ताहे यदा मिलितवन्तः तदा प्रथमपाठे तत्र यथा भवन्तः जानन्ति आहत्य 10 पाठाः सन्ति अत्र। प्रति पुस्तकं तत्र 10 पाठाः भवन्ति। प्रति एकरीत्या 12 क्षम्यतां 12 पाठाः भवन्ति। 12 पाठे तु तत्र प्रश्नपत्रिका भवति। अनन्तरं सामान्यतया 11 पाठे तत्र एकरीत्या पदानां सङ्ग्रहः इत्यादिकं तत्र क्रियते। अथवा कदाचित् अन्ये विषयाः अपि तत्र सूच्यन्ते। परन्तु मुख्यतया स्तरे यत् वयं पठामः तत्सर्वम् आरम्भिकेषु 10 पाठेषु तत्र भवन्ति। 1 to 10 सर्वं भवति। अनन्तरं प्रति पाठम् 8 अंशाः भवन्ति। तद् भवन्तः जानन्ति तत्र। सो तत्र शीर्षकम् इति वयं वक्तुं शक्नुमः। हेडर् तत्र। सो तत्र सामान्यतया प्रथमे शीर्षके व्याकरणं किञ्चित् तत्र व्याकरणस्य एतद् भवति। तदनन्तरं द्वितीयशीर्षके पदसङ्ग्रहः इति उदाहरणम् अत्र प्रथमे पाठे तद् पेज् नम्बर् 7 शिक्षापुस्तके पेज् नम्बर् 7। अनन्तरं तृतीय अंशः भवति प्रहेलिका इति। चतुर्थः अंशः भवति सुभाषितम् इति पेज् 9। प्रहेलिका सुभाषितं पेज् 9 तत्र। तदनन्तरं भवति काव्यकथा इति पेज् 10 तः आरभ्य भवति। शिशुपालवधम् अस्मिन् पुस्तके ततः चितानां श्लोकानां काव्यकथा मुख्यतया तत्र श्लोकः न भवन्ति। काव्यकथा इत्युक्ते तस्य काव्यम् अस्ति। कथावस्तु किं तद् किञ्चित् सारांशरूपेण अत्र सूच्यते। कुत्र? काव्यकथा इत्यत्र पञ्चमे अंशे पेज् 10 तः आरभ्य भवति। तदनन्तरं पेज् 12 मध्ये अन्वयरचना इति अस्ति। इत्युक्ते कोऽपि श्लोकः तं श्लोकं स्वीकृत्य वयं कथं विश्लेषणं कुर्मः इति। तत्र
अत्र सूचितमस्ति पूर्वमेव कुत्र परिचयस्तरे अन्वयरचनाविषये किञ्चित् सूचितमस्ति। भवन्तः पठितवन्तः स्युः। इदानीम् अग्रे तद् वयं पठामः इति कृत्वा तत्र अन्वयरचनाक्रमः कथं करणीयः इति तत्र सूच्यते। तद् षष्ठे पाठे भवति, अस्तु वा? अनन्तरं तत्र भिन्नानां श्लोकानाम् अन्वयरचना भवति, वयं पठामः। अनन्तरं सप्तमे पाठे पुनः प्रायः अन्यविषयाः व्याकरणविषयः अपि भवितुम् अर्हति। अत्र तु शिक्षा पुस्तके प्रथमपाठे पेज् नम्बर् 18 व्यञ्जनसन्धयः इति व्यञ्जनसन्धिविषये अत्र सूचितमस्ति, किञ्चित् व्याकरणमेव। सो अत्र तु व्यञ्जनसन्धिः, श्चुत्वसन्धिः, ष्टुत्वसन्धिः इत्यादिकं तत्र अस्ति। तदनन्तरं अष्टमः अंशः लौकिकन्यायाः इति सन्ति। सामान्यतया अन्येषु पुस्तकेषु अन्यविषयाः भवन्ति। शिक्षापुस्तके अष्टमः अंशः लौकिकन्यायाः इति। सो लौकिकन्यायाः तु भवन्तः अपि जानन्ति। तत्र कदाचित् अस्माकं भाषासु अपि इडियोमेटिक् एक्स्प्रेशन्स् इत्यादि रूपेण तथा भवन्ति। अत्र तु तत्र अन्यत् किमपि अस्ति, तद् तस्य विवरणं दातुम् अन्यस्य कस्यचित् निदर्शनं दीयते। उदाहरणस्य उदाहरणं काकतालीयन्यायः इति भवन्तः तु तद् सम्यक् जानन्ति एव। आङ्ग्लभाषायां कोइन्सिडेन्स् इति वदामः। सो कदाचित् कश्चित् काकः तत्र सः उपविशति कुत्रचित् तालवृक्षे। ततः सः उड्डयते, ततः अन्यत्र गच्छति। तस्मिन् क्षणे एव यस्यां शाखायां सः उपविशति स्म पूर्वं, सा शाखा पतति। उदाहरणं ततः पत्रं पतति वा, शाखा एव पतति वा, किमपि भवतु, ट्विग् पतति वा। इत्युक्ते जनः चिन्तयेयुः, ओ काकः ततः गतः, तदर्थमेव तत् पतितमिति। परन्तु वयं चिन्तयामः व्यावहारिकदृष्ट्या तद् एकरीत्या तत्र शाखायाः समयः अपि आगतः आसीत्। तेन यदा काकः गतः तदा एव शाखा पतिता इति वदामः। सो काकताळीयन्यायः इत्युक्ते कोइन्सिडेन्स् इति वक्तुं शक्यते खलु? तदेव। परन्तु कदाचित् वयं अस्माकं जीवने अपि भवति कदाचित्। परन्तु वयं तथा अस्माकं विश्वासः भिन्नः भवति। वयं चिन्तयामः काकतालीयन्यायः नास्ति, तस्य पृष्ठतः अन्यत् किञ्चित् स्यात् इति चिन्तयामः। तद् अनन्तरम् एवं तत्र इतोपि अत्र अहम् उक्तवान् सामान्यतया 8 अंशाः इति। अस्मिन् प्रथमे पाठे तु इतोपि एकः विषयः अस्ति, सङ्ग्राह्यविषयाः इति 9मः अंशः। तत्र इत्युक्ते सामान्यतया अस्माभिः ज्ञातव्यम् इति भवति, तादृश ज्ञातव्याः इति विषयाः, तादृशविषयान् अत्र सूचयन्ति। सो एवं तत्र 10 पाठाः भवन्ति। प्रतिपाठं भिन्नानि शीर्षकाणि तदनुगुणं वयं पठामः। गतसप्ताहे वयं तत्र गतसप्ताहे सप्ताहद्वयं वा त्रयं न स्मरामि इदानीं, वयं एकरीत्या पुनरावर्तनमेव कृतवन्तः। तत्र विशेषणविशेष्यभावः तस्मिन् विषये किञ्चित् पठितवन्तः। तदनन्तरं तत्र क्रियापदानि भवन्ति। तत्र क्रियापदानां
तत्र मूलं धातुः धातवः द्विसहस्रं धातवः सन्ति तेषां विभजनं भिन्नप्रकारेण भवति उदाहरणं दशसु गणेषु ते विभक्ताः प्रथमगणः द्वितीयगणः तृतीयगणः दशमः गणः इति अनन्तरं प्रतिगणं तत्र नामानि भवन्ति भुवादिगणः इति प्रथमगणस्य नाम यत्र भू इति धातुः आरम्भे भवति तत्र चुरादिगणः इति चुर् इति धातुः तद् प्रथमे आदौ भवति इति चुरादिगणः दशमगणः एवं गणशः विभजनम् अथवा तेषां क्रियापदानां तत्र रूपाणि कथं भवन्ति इति कृत्वा तत्र परस्मैपदी रूपाणि अथवा आत्मनेपदी रूपाणि अथवा उभयपदी रूपाणि इति तत्र धातुः भवति परस्मैपदी धातुः आत्मनेपदी धातुः उभयपदी धातुः तत्र परस्मैपदी आत्मनेपदी इति भवति तत्र तु नकारः नकारान्तः नकारान्तः परस्मैपदिन् अथवा आत्मनेपदिन् अथवा उभयपदिन् शब्दः तेन प्रथमाविभक्तौ परस्मैपदी परस्मैपदिनौ परस्मैपदिनः आत्मनेपदी आत्मनेपदिनौ आत्मनेपदिनः उभयपदी उभयपदिनौ उभयपदिनः तथा यथा स्वामी स्वामिनौ स्वामिनः विद्यार्थी विद्यार्थिनौ विद्यार्थिनः तथा रूपाणि भवन्ति अनन्तरं तत्र द्वितीयं भवति सकर्मकः अकर्मकः धातुः इत्युक्ते सकर्मकः धातुः तस्य क्रियापदं यदा वाक्ये भवति तत्र कर्मपदं भवितुम् अर्हति यथा बालकः पठति पठ इति धातुः बालकः किं पठति बालकः पुस्तकं पठति इत्युक्ते पठ इति धातुः सकर्मकः तत्र कर्मपदं भवितुम् अर्हति इति परन्तु हसति इति क्रियापदं हस इति धातुः सः धातुः अकर्मकः किमर्थं तस्मिन् वाक्ये बालकः हसति तस्मिन् वाक्ये कर्मपदं भवितुं न अर्हति तदर्थमेव अकर्मकः बालकः हसति बालकः किं हसति उत्तरं नास्ति कर्मपदरूपेण उत्तरं न आगच्छति तदर्थमेव अकर्मकः धातुः इति वदामः एवं सकर्मकाः अकर्मकाः इति तद् ज्ञातवन्तः तदनन्तरं तत्र प्रयोगः इति किञ्चित् पठितवन्तः सर्वेषां धातूनां सकर्मकः धातुः भवतु अकर्मकः धातुः प्रथमगणीयः भवतु दशमगणीयः भवतु परस्मैपदी भवतु आत्मनेपदी भवतु उभयपदी भवतु सर्वेषां धातूनां कर्तरीप्रयोगे वाक्यानि भवन्ति इति ज्ञातवन्तः कर्तरीप्रयोगः इत्युक्ते किं कर्तृवाच्यम् इति वदामः उदाहरणं पठति बालकः पठति इति तद् कर्तरीप्रयोगः सो तत् इत्युक्ते क्रियापदं भवति अनन्तरं कर्तृपदं भवति सो क्रियापदं कर्तृपदम् अनुसरति पुरुषे वचने च तदर्थमेव कर्तृवाच्यम् इति वदामः कर्तृवाच्यं नाम क्रिया अस्ति किल तत्र वाक्ये सा क्रिया कर्तृपदम् अनुसरति तदर्थमेव कर्तरीप्रयोगः इति वदामः अवगच्छन्ति किल बालकः पठति बालकः खादति पुरुषः गच्छति इत्यत्र सर्वत्र कर्तरीप्रयोगः किमर्थं या क्रिया वर्तते सा क्रिया कर्तृपदम् तदनुगुणं भवति अनन्तरं कर्तरीप्रयोगस्य लक्षणानि वयं पठितवन्तः स्मरन्ति कर्तरी शीघ्रं वदामः त्रीणि लक्षणानि कानि कर्तरीप्रयोगस्य प्रथमं लक्षणं किम् कर्तृपदं प्रथमा विभक्तान्तं न प्रथमम् अहमेव उक्तवान् तद् क्रियापदं कर्तृपदम् अनुसरति पुरुषे वचने च इति प्रथमं लक्षणं द्वितीयं लक्षणम् इदानीं भवती यद् उक्तवती वदतु कर्तृपदं प्रथमा विभक्त्यान्तं भवति
प्रथमा विभक्तौ भवति। विभक्त्यामपि सम्यक् एव विभक्तौ भवति। अस्तु सम्यक्। अनन्तरं तृतीयं लक्षणं किम्? अन्य कोऽपि वदतु। अस्तु। तृतीयं लक्षणं किम्? कर्मपदं द्वितीया विभक्तौ। हा, कर्मपदं तत्र अस्ति तर्हि तद् द्वितीया विभक्तौ भवति। तत्र भवतु इत्येव नास्ति किल, किमर्थम् अकर्मकः धातुः भवति चेत् न भवति। तत्र एकरीत्या लक्षणद्वयं तत्र तृतीयं लक्षणं तत्र भवितुम् अर्हति। इदानीं कर्तरिप्रयोगः इति तथा। तर्हि कर्मणि प्रयोगः इत्युक्ते सकर्मकः धातुः तत्र अस्ति, तस्य कर्मणि प्रयोगः एव भवति। सो तत्र किं भवति कर्मणि प्रयोगे? क्रियापदं कर्मपदम् अनुसरति पुरुषे वचने च इति। अनन्तरं कर्तृपदं तृतीया विभक्तौ भवति। अनन्तरं कर्मपदं प्रथमा विभक्तौ भवति। अस्तु, तद् कर्मणि प्रयोगः। कर्तरि प्रयोगे यद् क्रियापदमस्ति तत्र अकर्मकः धातुः अस्ति, तर्हि तस्य भावे प्रयोगपरिवर्तनं यदा भवति तत्र भावे प्रयोगः इति वदामः। किमर्थं कर्मपदं नास्ति तदर्थमेव भावे प्रयोगः इति वदामः। यदा प्रयोगपरिवर्तनं कुर्मः भावे प्रयोगे तत्र क्रियापदं सर्वदा प्रथमपुरुषे एकवचने भवति। सर्वदा प्रथमपुरुषे एकवचने भवति, नथिङ्ग् एल्स्। तत्र किमर्थम् इत्युक्ते कर्मपदं नास्ति अनुसर्तुं, तदर्थमेव सर्वदा प्रथमपुरुषे एकवचने भवति। अनन्तरं द्वितीयं भवति तत्र कर्मपदं नास्ति एव, कर्तृपदमस्ति। कर्तृपदं तृतीया विभक्तौ भवति। अवगतम्? लिखितवन्तः वा? सो एवं तत्र कर्तरिप्रयोगे 2 or 3 लक्षणानि, कर्मणि प्रयोगे तत्र 3 लक्षणानि, भावे प्रयोगे लक्षणद्वयम्। अस्तु वा? कर्तरिप्रयोगस्य 2 or 3 सः धातुः कीदृशः तदनुगुणं, कर्मणि प्रयोगे लक्षणत्रयं, भावे प्रयोगे लक्षणद्वयम्। अस्तु वा? So किञ्चित् कर्मणि प्रयोगे कर्मपदं प्रथमा विभक्तौ भवति। सत्यम्। अस्तु, सो अनन्तरं वयम् एतदपि पठितवन्तः यत् तत्र उदाहरणं वर्तमानकाले सामान्यतया वयं स्वीकृत्य तत्र अभ्यासः भवतु इति उक्तवान् आसम्। न जानामि भवन्तः कृतवन्तः वा न वा इति। वयं तत्र एकवारं तत्र किञ्चित् तत् कुर्मः, कृत्वा अग्रे सरामः। अस्तु वा? सो तत्र भवन्तः किं कुर्वन्तु, 12 पेज् हैण्ड् अस्ति किल, तत्र पेज् 5 स्वीकुर्वन्तु। पेज् 5 स्वीकृत्य तत्र पठति इति प्रथमम् अस्ति किल। सो एकं वाक्यं कर्तरिप्रयोगे भवतु, तस्य एव प्रयोगपरिवर्तनं भवतु, कर्मणि अथवा भावे यथा योग्यम्। अस्तु वा? किं महोदय? तत्र 12 पेज् हैण्ड् इति प्राथमिकवर्गस्य प्रथम तत्र 12 पेज् हैण्ड् इति वदामः, पेज् 5 and 6। तत् प्रायः भवतां समीपे तत्र पूर्वम् अहं प्रेषितवान् इति स्मरामि। अस्ति वा? अस्ति महोदय। अस्तु अस्तु। तत्र क्रियापदान् स्वीकुर्मः, एकं वाक्यं कर्तरिप्रयोगे वदामः, अनन्तरं प्रयोगपरिवर्तनं कृत्वा तदेव वाक्यं पुनः वदामः। उदाहरणं, पठति, बालकः पुस्तकं पठति, बालकेन पुस्तकं पठ्यते इति अहम् उक्तवान्। अस्तु वा? इदानीं क्रीडति इति क्रियापदं, ज्योति, क्रीडति इति क्रियापदं तत्र क्रीडिति धातुः अकर्मकः धातुः।
म्यूट् मध्ये अस्ति भवती। बालकः क्रीडा क्रीडति। न तत्र तन्न भवति किल, क्रीडां क्रीडति न भवति। किमर्थमित्युक्ते क्रीडति अकर्मकः धातुः। सत्यं, कदाचित् वयं वदामः सः क्रिकेट् क्रीडति, साकर् क्रीडति इति वदामः, परन्तु तथा न वक्तव्यं, तद् अशुद्धं भवति। किमर्थमित्युक्ते क्रीडिति धातुः अकर्मकः, तदर्थमेव बालकः क्रीडाङ्गणे क्रीडति, बालकः कन्दुकेन क्रीडति, तथा किमपि वक्तव्यं। परन्तु तत् चिन्ता मास्तु, यत्र यत्र अकर्मकः धातुः भवति तत्र तत्र पदद्वयं पर्याप्तम्। उदाहरणं बालकः क्रीडति, बालकः क्रीडति, बालकेन क्रीड्यन्ते, क्रीड्यते, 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 क्रीड्यन्ते इत्युक्ते बालकाः इति भवति। तत्र बालकाः क्रीडन्ति, परन्तु तत्रापि क्रीडति क्रीडति अकर्मकः धातुः। वयं किम् उक्तवन्तः, भावे प्रयोगे प्रथमपुरुषे एकवचने एव भवति। बालकाः क्रीडन्ति, बालकैः क्रीड्यते, बालकैः क्रीड्यते। सो एवं कुर्मः। इदानीं ज्योति यद् उक्तवती तद् अनुसृत्य वयम् एकवचने वदामः परिवर्तनं कुर्मः, बहुवचने वदामः परिवर्तनं कुर्मः, वचनद्वये अपि कुर्मः, तेन वयम् अवगच्छामः। अस्तु वा? सरोजा भगिनी भवती करोतु। तृतीयं क्रियापदं किं? भवति। भवति इति अस्ति। प्रथमं कर्मणि रूपमेव खलु महोदय? न प्रथमं तु कर्तरिप्रयोगः। प्रथमं कर्तरिप्रयोगः एकवचने, अनन्तरं देवः प्रयोगपरिवर्तनं, तस्य एव प्रयोगपरिवर्तनम् एकवचने एव, अनन्तरं पुनः एकं वाक्यं कर्तरिप्रयोगे परन्तु बहुवचने, अनन्तरं परिवर्तनं। देवालये देवं देवः भवति। देव तत्र यदा अस्माकं भ्रमः इत्युक्ते आरम्भे न जानीमः किं वदामः, कदा भवति चेत् सुलभः मार्गः इत्युक्ते तत्र क्रियापदं स्वीकुर्वन्तु, एकं नामपदं योजयन्तु, तत् पर्याप्तं। देवः भवति पर्याप्तं, देवः भवति। अनन्तरं चिन्तयन्तु, भवति अकर्मकः धातुः अस्ति, तर्हि भावे प्रयोगः, देवेन भूयते, तावदेव। पुनः देवाः भवन्ति, अकर्मकः धातुः, भावे प्रयोगः इत्युक्ते क्रियापदं सर्वदा प्रथमपुरुषे एकवचने भवति, देवैः भूयते, पर्याप्तम्। अनन्तरं अन्यानि पदानि तत्र योजयितुं शक्नोति भवति। उदाहरणं देवः भवति, देवः देवालये भवति, देवः देवालये प्रतिदिनं भवति, उदाहरणम् उक्त्वा तस्य परिवर्तनं किम् अस्ति? परिवर्तनं पदद्वयस्य एव, देवेन देवालये प्रतिदिनं, तत्र परिवर्तनं नास्ति, भूयते, तत्र परिवर्तनम्। अवगतम्? आरम्भे भवन्तः किं कुर्वन्तु, बहु अन्यत् मा योजयन्तु, केवलं यद् आवश्यकं तद् योजयन्तु। तर्हि तत्र विजया भगिनी, अनन्तरं क्रियापदं किम् अस्ति इति किल? अस्ति। प्रकाशः अस्ति। प्रकाशः अस्ति, सम्यक्। प्रकाशेन भूयते। सम्यक्, प्रकाशेन भूयते। इदानीं बहुवचने किं भवति? प्रकाशाः सन्ति, प्रकाशैः भूयते। सम्यक्, उत्तमं, सम्यक्। शीतल भगिनी, अनन्तरक्रियापदं? अस्ति अपि अकर्मक धातु एव। सत्यम्, अस्य इति धातुः अकर्मकः धातु। ओके ओके। परन्तु किं भवति तत्र कदाचित् भूधातोः रूपाणि स्वीकरोति। तद् किमर्थमित्युक्ते अस् धातोः एव सर्वाणि रूपाणि न सन्ति, कदाचित् इट् बारोस् भूधातोः। कदाचित् अस्माकं गृहे भवति किल,
भगिनीद्वयम् अस्ति, एका भगिनी किं करोति, मम एतत् वस्त्रं नास्ति, भवत्याः वस्त्रं ददातु इति स्वीकृत्य धरति किल, तथा अस् धातुः भू धातोः वस्त्रं स्वीकृत्य धरति। शीतल महोदय भगिनी। अष्टाध्यायी पाठे अस्यते इति अस्ति तत्र भवति, परन्तु दोषं वा तत् दोषः नास्ति, सम्यक् एव, परन्तु तद् एतदपि स्वीकरोति, भूयते एव साधारणतया भूयते इति प्रसिद्ध। सत्यं सत्यं, चिन्ता नास्ति, कदाचित् भवति, भविष्यत्काले तु भविष्यति एव, भविष्यत्कालरूपं तु नास्ति, अस्यते इति भवति। भगिनि लिखति, लिखति सकर्मक धातु अस्ति। सीता कथां लिखति। अस्तु, इदानीं तदेव प्रयोगपरिवर्तनं। कर्मणि सीतया कथा लिख्यते। सीतया कथा लिख्यते। अस्तु, बहुवचनं सीताः कथां लिखन्ति। सीताः कथं लिखन्ति। अस्तु, कथां लिखन्ति। कर्मणि प्रयोगं सीताभिः कथा सीताभिः कथा लिख्यते। कथा लिख्यते, कथाः लिख्यन्ते। यदि कथाः इति बहुवचने भवति कर्तरी प्रयोगे, तर्हि सीताभिः कथाः लिख्यन्ते इति। परन्तु यदा वयं तत्र एकवचने बहुवचने तद् कुर्मः, तत्र तु किं वदामः, तत्र उदाहरणं सीता कथां लिखति। इदानीं सीता इति मास्तु, बालिका इति स्वीकुर्मः। बालिका कथां लिखति, बालिकाः कथां लिखन्ति। उदाहरणं तत्र आङ्ग्लभाषा अपि तथैव वदामः किल, गर्ल् writes a story, girls write a story. Tatra we don't say तत्र स्टोरीस् ते लिखन्ति इति न वदामः। किमर्थमित्युक्ते सर्वाः बालिकाः एकामेव कथां लिखितवत्यः अथवा लिखन्ति। तर्हि तत्र बहुवचने यदा वदामः तदा तु केवलं कर्तृपदस्य क्रियापदस्य एव परिवर्तनं, वचनपरिवर्तनम्। अस्तु, सम्यक्। बालिका कथां लिखति, बालिकया कथा लिख्यते एकवचने। बालिकाः कथां लिखन्ति, बालिकाभिः कथा लिख्यन्ते। कथा लिख्यते, क्षम्यतां, मम दोषः, कथा लिख्यते। पुनः बालिकाभिः कथा लिख्यते। अस्तु, बालिकाभिः कथाः लिख्यन्ते। यदि तत्र कथाः इति बहवः कथाः प्रथमे इत्युक्ते वाक्ये कर्तृवाच्ये वाक्ये तथा बहुवचने अस्ति कथाः इति, तर्हि अत्रापि तथा भवति, कथाः लिख्यन्ते इति, नो चेत् न भवति। अस्तु, ज्योति इतोपि एकं चक्रं कृत्वा समापयामः एतत्। लिखति अनन्तरं किमस्ति? खादति। खादति। खादति, वदतु। खादति, बालकः खादति। इदानीं बहुवचनं वदामि वा? न, प्रयोगपरिवर्तनं। सर्वदा किं करणीयमस्ति? एकवचने एकं वाक्यं, प्रयोगपरिवर्तनं, अनन्तरं बहुवचने वाक्यं परिवर्तनं। बालकैः खाद्यते। बालकेन खाद्यते। बालकेन खाद्यते।
इदानीं बहुवचने बालकाः बालकाः खाद् खादन्ति खादन्ति बा बालकैः खाद्यन्ते खाद्यते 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 इदानीं किम् अस्ति तत्र प्रथमं किमस्ति कर्तरिप्रयोगे एकवचने एकं वाक्यम् अस्तु वा बालकः खादति इदानीं खादति इति तत्र कर्मणि क्षमता सकर्मकः धातुः खादति तत्र खादति सकर्मकः धातुः तदा सकर्मकः धातुः इति जानीमः कर्मपदे योजयामः तेन सुलभं भवति बालकः अन्नं खादति बालकः रोटिकां खादति बालकः कदलीफलं खादति किमपि तत्र योजयामः तेन किं भवति तत्र यदा प्रयोगपरिवर्तनं भवति तदा क्रियापदस्य वचनं किमिति ज्ञातुं शक्नुमः सम्यक् रीत्या अस्तु वा भवती पुनः करोतु बालकः एकवचने वाक्यं वदतु बालकः फलं खादति अस्तु प्रयोगपरिवर्तनं करोतु बालकेन फलं खाद्यते सम्यक् इदानीं पुनः कर्तरिप्रयोगस्य वाक्यमस्ति किल बालकः फलं खादति तत्र वचनपरिवर्तनं करोतु बालकाः फलानि खाद्यन्ते न खादन्ति पुनः बालकाः फलानि खादन्ति फलानि इति न आवश्यकं तत्र फलं खादन्ति बालकाः फलं खादन्ति यदा वचनपरिवर्तनं कुर्मः वचनपरिवर्तनं सर्वेषां पदानाम् इति न आवश्यकं क्रियापदस्य कर्तृपदस्य पर्याप्तं तत्र इदानीं प्रयोगपरिवर्तनं करोतु बालकैः फलं खाद्यन्ते न खाद्यते एव खाद्यते किमर्थम् इत्युक्ते फलमिति एकवचने अस्ति तदर्थमेव तद् भवन्तः अवगच्छन्तु इत्येव अहं वदामि एकवचने वदन्तु इति अस्तु वा सरोजा भगिनी खादति अनन्तरं किमस्ति मिलति इति मिल इति अकर्मकः धातुः सकर्मकः नास्ति मिल्यते खलु रूपं मिल्यते सत्यं रामः मित्रं मिलति न अकर्मकः इति उक्तवान् रामः मिलति रामेण मिल्यते तत्र महोदय मेल्यते नास्ति वा भविष्यत्काले मेलिष्यति इति तद् भिन्नं भगिनि मिल्यते सो पुनः बालकः अथवा रामः मिलति रामेण मिल्यते इति इदानीं भवती तत्र बहुवचने वदतु तदेव वाक्यं रामाः तदर्थमेव यदा वदामः बालकः मित्रम् इत्यादिकं वयं वदामः तेन सुलभं भवति बालकः मिलति बालकाः मिलन्ति वदतु बालकाः मिलन्ति बालकाभिः मिल्यते पुल्लिङ्ग बालकः इति पुल्लिङ्गे बालकैः मिल्यते तद् उक्त्वा अनन्तरं तत्र अकर्मकः धातुः अन्यानि पदानि योजयामः कर्मपदं न भवति परन्तु अन्यानि पदानि भवन्ति उदाहरणं बालकः मित्रेण सह मिलति बालकेन मित्रेण सह मिल्यते बालकेन मिल्यते अस्ति एव सो मित्रेण सह
समानं, तत्र तु परिवर्तनं नास्ति। बालकेन मित्रेण सह मिल्यते। तथैव बहुवचने बालकाः मित्रेण सह मिलन्ति, बालकैः मित्रेण सह मिल्यते। तत्र किमर्थं कृते अकर्मकः धातुः मिल्यते इत्येव भवति। विजया भगिनी, अनन्तरक्रियापदम्। हसति वा? हसति। छात्रः हसति, छात्रेण हस्यते। हस्यते, सम्यक्। इदानीं तदेव बहुवचने वदतु। छात्राः हसन्ति, छात्रैः हस्यन् हस्यते। हस्यते एव, हस्यते एव। हस्यते, तदेव। इदानीं तदेव वाक्यं यथा सरोजा भगिनी तत्र योजितवती मित्रेण सह इति, भवती अपि तत्र कर्मपदं न भवति, अकर्मकः धातुः, अन्यत् किमपि योजयतु। उदाहरणं बालकः हसति। रामेण सह। अस्तु, बालकः रामेण सह हसति, अस्तु, अम्बया सह। अम्बया सह हसति, उच्चैः हसति, गृहे हसति, सायङ्काले हसति, सम्यक् हसति, किमपि तथा वयं वक्तुं शक्नुमः, अस्तु वा? परन्तु तेषां पदानां तु परिवर्तनं न भवति। शीतल भगिनी, अनन्तरक्रियापदम्। निन्दति। निन्दति, निन्दति इति सकर्मकः धातुः। सकर्मकधातुः। निन्दति, सत्यं। तत्र पत्नी निन्दति, पत्नी कं निन्दति, पत्नी पतिं निन्दति। निन्दति, ओके। छात्रः, शिक्षकः छात्रं निन्दति। अस्तु, शिक्षकः छात्रं निन्दति, शिक्षकेण छात्रं निन्द्यते। शिक्षकेण छात्रः निन्द्यते। सम्यक्। इदानीं तदेव भवति बहुवचने वदतु। शिक्षकाः छात्रान् छात्रं निन्दन्ति। शिक्षकाः छात्रं निन्दन्ति, शिक्षकैः छात्रं निन्द्यते। छात्रः, शिक्षकैः छात्रः निन्द्यते। सम्यक्। तत्र एवं प्रयोगपरिवर्तनं कृपया भवन्तः एवम् अभ्यासं भवन्तः पुनः कुर्वन्तु। सो आरम्भे भवन्तः किं कुर्वन्तु, क्रियापदमस्ति, उदाहरणं निन्दति, अनन्तरं क्रियापदं किं? धावति। धावति इति अस्ति। सो धावति इति क्रियापदं तद् कदाचित् सकर्मकः, कदाचित् अकर्मकः। कदा सकर्मकः? तद् यदा दन्तधावनं करोति, दन्तं धावति, तत्र तु यदा शुचि विषये भवति तदा तु सकर्मकः, परन्तु गतिक्रिया भवति तदा तु अकर्मकः। उदाहरणम् अश्वः धावति, अश्वः धावति, अश्वेन धाव्यते, अश्वाः धावन्ति, अश्वैः धाव्यते। किमर्थं? धावति तत्र तु अकर्मकः धातुः। इदानीं तत्र अन्यानि पदानि योजयामः। अश्वः वेगेन धावति, अथवा क्रीडाङ्गणे धावति, सायङ्काले किमपि तथा। तेन किं भवति? अश्वेन क्रीडाङ्गणे धाव्यते, अश्वः क्रीडाङ्गणे धावति, अश्वाः क्रीडाङ्गणे धावन्ति, अश्वैः क्रीडाङ्गणे धाव्यते इति भवति, अस्तु वा? केवलं दन्तः इति भवति। उदाहरणं बालकः दन्तं धावति इति, बालकेन दन्तः धाव्यते,
तत्र तु सकर्मकः धातुः। स्पेसिफिकली यदा एतद् भवति दन्त शुचिकार्यं भवति, शौचकार्यं तद् तत्र तथा वदामः। अस्तु। हा। सो केवलं केवलं दन्तधावनविषये एव सकर्मकः। सकर्मकः न तत्र पादधावनम् अपि भवति, परन्तु यदा शुचिः तत्र भवति, शुचिकार्यं भवति, तदा धाविति धातुः सकर्मकः। गतिक्रिया भवति तत्र तु अकर्मकः तथा। अस्तु। परन्तु एतत् किञ्चित् व्याकरणांशः न आवश्यकम् इदानीं। सो भवन्तः अस्मिन् सप्ताहे अन्यानि क्रियापदानि यानि सन्ति एकवारम् अभ्यासं कुर्वन्तु। अहं चिन्तयामि तत्र सर्वं कर्तुं तत्र समयः इत्युक्ते तावान् समयः न भवति। एकक्षणम् एकक्षणम् एकक्षणम्। ग्रुप् काल् मध्ये योजितवन्तः तद् स्वीकरणीयमेव अभवत्। अस्तु महोदय एकः क्लारिफिकेशन् पुनः कृपया पुनः वदतु। धावति अकर्मः धातुरूपम् अश्वः धावति, तदनन्तरं भवान् उक्तवान् खलु शुचि सूच्यवाच्यकं। इदानीं कुर्मः। इदानीं धावति इति क्रियापदं, धाविति धातुः अकर्मकः धातुः इति चिन्तयामः, गतिक्रिया इव चिन्तयामः। शुचि इत्यादिकम् अनन्तरं चिन्तयामः। अस्तु वा? इदानीम् आरम्भे किमर्थम् इत्युक्ते यदा वयं व्याकरणविशेषं तत्र प्रविशामः तर्हि मूलं यदस्ति तद् विस्मरामः। इदानीं मूलं किमस्ति? बालकः धावति, बालकेन धाव्यते, बालकाः धावन्ति, बालकैः धाव्यते, अथवा अश्वः अपि यत्किमपि भवतु। अस्तु वा? तदेव स्वीकुर्वन्तु। अस्तु वा? इदानीं तु फार् द टैम् बीइङ्ग् सकर्मकः इति मा चिन्तयन्तु। अस्तु वा? अकर्मकः इत्येव चिन्तयन्तु। सो तथा भवन्तः अस्मिन् सप्ताहे अन्येषां क्रियापदानाम् एवं तत्र कर्तरिप्रयोगे वाक्यम्, अनन्तरं यथायोग्यं प्रयोगपरिवर्तनं, पुनः कर्तरिप्रयोगवाक्यं परन्तु बहुवचने, पुनः प्रयोगपरिवर्तनम्। अस्तु वा? तदनुगुणम् अनन्तरं तत् कृत्वा तृतीयं पदम्, उदाहरणं सकर्मकः धातुः कर्मपदं योजयन्तु, अकर्मकः धातुः अन्यत् किमपि पदं, यथा अहम् उक्तवान् अश्वः क्रीडाङ्गणे धावति, अश्वः सायङ्काले धावति, अश्वः वेगेन धावति, तथा अन्यत् किमपि पदं कर्मपदेतरं पदं योजयित्वा पुनः वाक्यानि वदतु। अस्तु वा? वयम् अग्रे सरामः। तर्हि इतोपि द्वित्रः अंशाः आसन्, परन्तु तद् अग्रिमसप्ताहे ते अंशाः के इति वयं तत् पठामः। मुख्यतया गतसप्ताहे वयं कृदन्तरूपाणि तस्मिन् विषये आरम्भं कृतवन्तः। कृदन्तम् इति किम् इति अहम् उक्तवान्। तत्र कृदतिङ् इति भवति इति, इत्युक्ते पाणिनिः कृत् इत्युक्ते किं, कृत् प्रत्ययः इत्युक्ते के, तन्निमित्तं सः एक सूत्रं तत्र योजयति। कृदतिङ् इति तत्र पदद्वयमेव अस्ति। कृत् इति एकं पदम्, अतिङ् इति द्वितीयं पदम्। तेन एव सः कृत् प्रत्ययः कः इति सम्यक् रीत्या वेरि प्रिसैस्लि सः वदति। सो सामान्यतया धातोः अनन्तरं किम् आगच्छति? तिङ् प्रत्ययः आगच्छति धातोः अनन्तरं सः धातुः क्रियापदं भवति। यथा गम् इति धातुः तिङ् प्रत्ययः आगच्छति, तेन गच्छति इति क्रियापदम्। पठ इति धातुः तिङ् प्रत्ययः आगच्छति, तेन
पठति इति क्रियापदम्। पठति इति केवलं वर्तमानकाले प्रथमपुरुषे एकवचने वदामि, तथा अन्यानि रूपाणि भिन्नेषु लकारेषु तत्र पठिष्यति, पठेत्, पठतु इत्यादिकं रूपाणि सन्ति किल, तत्सर्वं भवति। इदानीं सः धातुः पठ अथवा गम् इति धातुः तिङ् प्रत्ययः न आगच्छति, अन्यत् किमपि आगच्छति। सः प्रत्ययः तिङ् स्थाने आगच्छति, परन्तु तिङ् नास्ति, तद् वक्तुं सः अतिङ् इति वदति। अतिङ् इत्युक्ते तत् सः प्रत्ययः तिङ् नास्ति, परन्तु तिङ् यत्र गच्छति तत्रैव गच्छति इति अर्थः। तिङ् कुत्र गच्छति? धातोः अनन्तरं गच्छति। तथा कृत् प्रत्ययः अपि धातोः अनन्तरं गच्छति, परन्तु तिङ् नास्ति, अतिङ् इति वदति सः, कृदतिङ् इति। सो कृत् इत्युक्ते एकरीत्या तत्र 140 140 अथवा 141 प्रत्ययाः सन्ति। ते सर्वे एकः गणः, तस्य गणस्य नाम भवति कृत् प्रत्ययः गणः, कृत् प्रत्यय गणः इति। अस्तु वा? सो वयं तु पूर्वं पठितवन्तः, उदाहरणं गतवान् गतवती, तत्र गम् इति धातुः तवतु इति प्रत्ययः, तथैव गत्वा इति जानीमः, गम् इति धातुः त्वा इति प्रत्ययः, गन्तुम् इति जानीमः, गम् इति धातुः तुमुन् इति प्रत्ययः तत्र। एवं भिन्नाः कृत् प्रत्ययाः सन्ति। कांश्चन प्रत्ययान् वयं पूर्वं पठितवन्तः। अस्मिन् पाठे नूतनम् एकं, तत्र वयं गतसप्ताहे आरम्भं कृतवन्तः, शत्रुप्रत्ययः इति। परस्मैपदी धातवः ये भवन्ति तेषां कृते शत्रु इति कश्चित् कृत् प्रत्ययः तत्र भवति। तेन तत्र या क्रिया भवति, इदानीं तु क्रियापदं न भवति, यदा कृदन्तुरूपाणि सर्वाणि क्रियापदानि न सन्ति। क्रियापदस्य अर्थं ददति, परन्तु क्रियापदं न सन्ति, क्रियापदानि न भवन्ति। यथा गतवान् गतवती इति वदामः, तत्र तु क्रिया अस्ति, गतवान् गच्छति इति अर्थः, गतवान् इति आगच्छति इति अर्थः, परन्तु क्रियापदं नास्ति। क्रियापदं नास्ति चेत् नामपदं। नामपदम् इत्युक्ते यथा रामः रामो रामाः रूपाणि भवन्ति किल, तथा गतवान् गतवन्तौ गतवन्तः इति रूपाणि भवन्ति, शब्दरूपाणि। गतवती गतवत्यौ गतवत्यः इति शब्दरूपाणि। कदाचित् तथा शब्दरूपाणि भवन्ति, कदाचित् अव्ययं भवति, यथा गन्तुम् इति अव्ययं, तत्र तु शब्दरूपाणि न सन्ति। गत्वा इति सप्तसु विभक्तिषु त्रिषु लिङ्गेषु त्रिषु वचनेषु समानं रूपं, तत्र तु परिवर्तनं न भवति। तथैव अत्र शत्रुप्रत्ययः इति यः भवति, महोदय एकनिमिषम्। त्वान्तं तुमुनन्तं ल्यबन्तम् एतानि सर्वाणि कृत् प्रत्ययाः सन्ति। सत्यं, त्वा इति प्रत्ययः, तुमुन् इति प्रत्ययः, एते सर्वे कृत् प्रत्ययाः। सत्यं, सो शत्रन्तमपि कृत् प्रत्ययमेव। शत्रु अपि कृत् प्रत्ययः। सो कृत् प्रत्ययः इत्युक्ते किं? तत्र यथा अहम् उक्तवान्, पाणिनिः उक्तवान् अस्ति, कृत् प्रत्ययः इत्युक्ते प्रथमं तु धातोः अनन्तरमेव आगच्छति। धातुः अस्ति किल, गम् पठ, धातोः अनन्तरमेव आगच्छति, परन्तु तिङ् नास्ति, तदेव। सो इत्युक्ते गतवान्, तत्र तवतु इति प्रत्ययः, गन्तुं तुमुन् इति प्रत्ययः, एते प्रत्ययाः सर्वदा धातुः यत्र अस्ति तत्रैव गच्छन्ति, अन्यत्र न गच्छन्ति। परन्तु धातुः नास्ति, नामपदमेव। परन्तु धातुः नास्ति, नामपदमेव, क्रियापदं नास्ति, नामपदं। क्रियापदं न भवति। धातुः इत्युक्ते भिन्नं किल, धातुः मूलं, धातुः न, क्रियापदं न, क्रियापदं न भवति। सत्यं, क्रियापदस्य अर्थं ददाति, सत्यं।
अर्थं ददाति परन्तु नामपदरूपाणि नामपदमेव वा विभक्त्यान्तं सत्यं विभक्तिरूपाणि संस्कृत व्याकरणे पदम् इत्युक्ते पदद्वयमेव क्रियापदम् अथवा नामपदम् क्रियापदं नास्ति चेत् नामपदमेव तत्र अव्ययमिति भवति सत्यं परन्तु एकरीत्या अव्ययमपि नामपदमेव सर्वाणि नामपदानि अस्तु शीतल भगिनी भवत्याः प्रश्नस्य समाधानं प्राप्तम् आम् महोदय अस्तु तो तत्र शत्रु इति प्रत्ययः एषः प्रत्ययः केवलं परस्मैपदी धातूनां कृते एव भवति इत्युक्ते तत्र गम् इति धातुः परस्मैपदी धातुः तत्र तदनन्तरमेव शत्रुप्रत्ययः आगच्छति वर्धते अथवा वर्तते इति क्रियापदमस्ति आत्मनेपदी रूपं तत्र तत्र वृत् अथवा वृद्ध इति तत्र यः धातुः भवति सः धातुः आत्मनेपदी धातुः तत्र शत्रु न आगच्छति अन्यः कश्चित् प्रत्ययः शानच् इति अस्ति सः प्रत्ययः आगच्छति तद् अनन्तरं पठामः इदानीं केवलं परस्मैपदीनां कृते यः प्रत्ययः विहितः इत्युक्ते तत्र भवतु इति तत्र व्याकरणे अस्ति शत्रुप्रत्ययः तस्मिन् विषये वयं पठामः अस्तु वा सो तत्र सामान्यतया शत्रुप्रत्ययः भवतु शानच् प्रत्ययः भवतु एतद्वयमपि या क्रिया भवति सा क्रिया इतोपि प्रवर्तते इति सूचयितुं सः प्रत्ययः इत्युक्ते यथा आङ्ग्लभाषया गो इति क्रियापदं गोयिङ्ग् इति वदामः वयं तत्र इत्युक्ते सा क्रिया इतोपि प्रवर्तते कंटिन्यूइंग तत्र तन्निमित्तं शत्रुप्रत्ययः अथवा शानच् प्रत्ययः अस्तु वा इदानीं तत्र वयं किं कुर्मः पुनः क्रियापदकोष्ठकं स्वीकुर्मः पठति तत्र एकं वाक्यं वयं किं कुर्मः बालकः पठति बालकः पठन् अस्ति इति वदामः अस्तु वा यत्र यत्र भवति अस्ति इति अस्ति तद् मास्तु अन्यानि क्रियापदानि स्वीकृत्य वयं कुर्मः शीघ्रं वदामः शीतल भगिनी आरम्भं करोति वा पठति आरम्भं करोति पठति बालकः पठति बालकः पठन् अस्ति तथा विजया भगिनी क्रीडति बालकः क्रीडन् गच्छति बालकः क्रीडति बालकः क्रीडन् अस्ति वाक्यद्वयमपि वदामः अस्तु वा ज्योति महोदय एकः प्रश्नः परन्तु शत्रुप्रत्ययः क्रियाद्वयं समान तथा नास्ति वा तथा नास्ति प्रथमम् एतत् पठामः अनन्तरं तत् पठामः ज्योति अत्रापि क्रियाद्वयम् अस्ति कुत्र अस्ति पठति पठन् अस्ति पठ इति धातुः अस् इति धातुः धातुद्वयम् आगतं किल भवतु पठामः अनन्तरं ज्योति भवति मास्तु अस्ति मास्तु भवति मास्तु अस्ति मास्तु सः लिखति सः लिखन् अस्ति अस्तु सरोजा भगिनी बालकः खादति बालकः खादन् अस्ति पुनः एकचक्रं कुर्मः शीघ्रं शीतल भगिनी शिक्षकः मिलति शिक्षकः मिलन् अस्ति शिक्षकः मिलन् अस्ति विजया भगिनी तत्तु अकर्मकः खलु महोदय न चिन्ता नास्ति सकर्मकः अकर्मकः तद् केवलं कर्मपदविषये अत्र तु कर्मपदविषयः नास्ति किल अत्र तु केवलं शत्रुप्रत्ययविषयः तो मिलति मिलन् अस्ति स मिलन् एकक्षणं बालकः मिलति बालकः मित्रेण सह मिलति बालकः मित्रेण सह मिलन् अस्ति he is still meeting कदाचित् उदाहरणं तत्र कोऽपि जनः आगच्छति
तेन सह भवत्याः पतिः मिलति उदाहरणम्। अनन्तरं भवत्याः पुत्रः आगत्य पिता कुत्र अस्ति इति पृच्छति। तदा भवती वदति भवतः पिता इतोपि यः जनः आगतः तेन सह मिलन् अस्ति इति वदति। अवगतम्? अविद्या भगिनी, अनन्तरक्रियापदम्। हसति, शिशुः हसन् निद्राति। अस्ति, हसन् अस्ति। किमर्थम् इत्युक्ते we need to get that in our mind. So इत्युक्ते या क्रिया अस्ति सा क्रिया प्रवर्तते इति वक्तुं तत्र अनन्तरम् अन्य क्रिया अनन्तरं वदामः। इदानीं तु आरम्भे प्रथमं तु वयं जानीमः रूपं किं भवति इति। निद्राति, शिशुः हसन् अस्ति, अनन्तरं कार्यं करोति। तदनन्तरं वदामः। इदानीं तु शिशुः हसति, शिशुः हसन् अस्ति। पुनः एकवारं शीघ्रं कुर्मः। शीघ्र भगिनी, हसति अनन्तरं अम्बा निद्राति, अम्बा निद्रन् अस्ति। अम्बा अम्बा स्त्रीलिङ्गे मास्तु, पुल्लिङ्गे भवतु। ओके, जनकः निद्राति, जनकः निद्रन् अस्ति वा? निद्रन् अस्ति, निद्रन् अस्ति, निद्रन् अस्ति इति चिन्तयामि अहमपि। इदानीं ममापि भ्रमः। वदामि निद्रन् अस्ति एव प्रायः। ज्योति, क्रियापदं निन्दति खलु भगिनि? अहं करोमि तत्, अहं करोमि इदानीं। अस्तु अस्तु, ज्योति करोतु करोतु। पतिः निन्दति, पतिः निन्दन् अस्ति। अस्तु, सरोजा भगिनी। धावति, अश्वः धावति, अश्वः धावन् अस्ति। अविद्या भगिनी। छात्रः पठति, छात्रः पतति, छात्रः पतन् अस्ति। सम्यक्। इदानीं किं कुर्मः? अत्रैव अस्ति इति वयं योजितवन्तः। अस्ति इति मास्तु, अन्यत् किमपि क्रियापदं योजयामः। तत् कथं योजयामः? प्रथमं भवन्तः वाक्यद्वयं कुर्वन्तु। उदाहरणं बालकः गच्छति, बालकः गायति। इदानीं तत्र क्रियापदकोष्ठकं तत्र क्रमशः एव करणीयमिति नास्ति। मनसि यत् क्रियापदम् आगच्छति तत् क्रियापदं, परन्तु योग्यं क्रियापदं तत्र भवतु। उदाहरणं बालकः गच्छति, बालकः गायति, बालकः गच्छन् गायति। सो गच्छति सः, गमनसमये सः किमपि गीतं गायति, सः गच्छन् गायति। अस्तु वा? सो एवम् आरम्भे किं कुर्मः? एकं चक्रम् आरम्भे वाक्यद्वयं वदामः। बालकः गच्छति, बालकः गायति। अनन्तरं योजयामः, बालकः गच्छन् गायति। अन्ततो गत्वा वाक्यत्रयं वदामः। अस्तु वा? शीतल भगिनी, यत्किमपि तत्र क्रियापदकोष्ठकं क्रियापदकोष्ठकं किं क्रियापदमिति ज्ञातुं, परन्तु क्रमशः एव गन्तव्यमिति नास्ति। बालकः वदति, बालकः स्मरति, बालकः वदन् स्मरति। सम्यक्। ज्योति, व्याघ्रः पश्यन्ति, शीघ्रं धावति, व्याघ्रः पश्यति, शीघ्रं धावति, व्याघ्रः पश्यन् शीघ्रं धावति। व्याघ्रः पश्यति, व्याघ्रः धावति, व्याघ्रः पश्यन् धावति। अस्तु, सरोजा भगिनी। बालकः लिखति, बालकः निद्राति, बालकः लिखन् निद्राति। अस्तु, विजया भगिनी। छात्रः स्मरति, छात्रः वदति, छात्रः स्मरन् वदति। सम्यक्। इदानीं तु अवगतवन्तः कथं भवति इति। कुत्रचित् किञ्चित् किं कुत्रचित् किं भवति? भेदः, तत्र भेदः न, किं वदामः, पैटर्न् किञ्चित् भिन्नं भवति। उदाहरणं ददाति इति क्रियापदं, तत्र तु ददत् इति भवति। तत्र कुत्रचित् तथा भवति। वयं तन्निमित्तं पुस्तकमस्ति किल, पुस्तकं दृष्ट्वा
कुत्र भेदः नास्ति इत्यादिकं सामान्यतया पैटर्न एवमेव। अनन्तरं वयं तु जानीमः तत्र भवत् इति शब्दः उदाहरणं तकारान्तः पुल्लिङ्गः भवत् शब्दः। सो तदनुगुणं भवान् भवन्तौ भवन्तः इति वदामः किल। तथैव अत्रापि गच्छत् इति रूपं इति शब्दः गच्छत् इति शब्दः तकारान्तः पुल्लिङ्गः गच्छत् शब्दः तेन गच्छन् इति प्रथमा विभक्ति एकवचने गच्छन् गच्छन्तौ गच्छन्तः गच्छन्तं गच्छन्तौ गच्छतः गच्छता गच्छद्भ्यां गच्छद्भिः गच्छते गच्छद्भ्यां गच्छद्भ्यः गच्छतः गच्छद्भ्यां गच्छद्भ्यः गच्छतः गच्छतोः गच्छतां गच्छति गच्छतोः गच्छत्सु इति सप्तसु विभक्तिषु रूपाणि भवन्ति। एतानि रूपाणि वयम् अन्यविषयेपि जानीमः, केवलम् अत्र भवति इति यदि तथा चिन्तयामः सुलभं भवति तावदेव। अस्तु वा? इदानीं परन्तु महोदय कथं जानाति क्षत्रन्त गच्छति उपयोगं कुर्मः वा करोति वा? वाक्यमस्ति चेत् वाक्ये गच्छति बालकः गच्छति हसति सपोज अस्ति चेत् कथं जानाति what kind of गच्छति he is using? तत्र इदानीं किम् अस्ति भगिनी, एकक्षणं सो तत्र भवत्याः भ्रमः अस्ति। इदानीम् अहम् उक्तवान् तकारान्तः पुल्लिङ्गः गच्छत् शब्दः तत्र गच्छन् गच्छन्तौ गच्छन्तः इति प्रथमा विभक्तौ गच्छति गच्छतोः गच्छत्सु इति सप्तमी विभक्ति इति उक्तवान् अहम्। अस्तु वा? तत्र भवत्याः भ्रमः अस्ति। सप्तमी एकवचने गच्छति इति भवति, अनन्तरं गच्छति इति क्रियापदमस्ति, वयं कथं जानीमः इति। कथं जानीमः? उदाहरणं भवती एव एकं वाक्यं वदतु। बालकः इति भवतु वाक्ये, गच्छति अपि भवतु, एकं वाक्यं करोतु। बालकः पाठशालां गच्छति। बालकः पाठशालां गच्छति। इदानीं भवती तत्र गच्छति अस्ति किल, तत्र शत्रन्तरूपं योजयतु, अनन्तरं वदतु तदेव वाक्यं। बालकः पाठशालां गच्छति इति उक्तवती, पूर्वं स्मरति किल भवती उक्तवती बालकः निद्राति, बालकः निद्रन् अस्ति इति अहमपि इदानीं न स्मरामि, वदामि किमिति। तथा वदतु, बालकः पाठशालां गच्छति गच्छति न न न न न बालकः पाठशालां गच्छति अस्ति किल भगिनी, बालकः पाठशालां गच्छति अस्ति किल, गच्छन् अस्ति। बालकः पाठशालां गच्छन् अस्ति। सो तत्र गच्छन् सः अस्ति मास्तु, गायतु सः। इदानीं वदतु, बालकः पाठशालां गच्छन् गायति। इदानीं किम् अस्ति? बालकः पाठशालां गच्छन् गायति इति अस्ति। अस्तु वा? इदानीं वन् स्टेप् किञ्चित् पृष्ठतः गच्छामः। गत्वा तत्र किं भवति? सामान्यतया कृदन्तरूपाणि सर्वाणि विशेषणानि भवन्ति। सामान्यतया उदाहरणं गतवान् इति अस्ति। बालकः गतवान् इति वदामः। तत्र एकरीत्या किं वक्तव्यं? बालकः गतवान् अस्ति इति वाक्यं, परन्तु तत्र किं तत्र उद्देशः कः? गतवान् बालकः अस्ति इति वक्तव्यं। तथैव बालिका गतवती इति वदामः, तत्र वाक्यं किं भवति? बालिका गतवती अस्ति, परन्तु वयं किम् अस्माकम् उद्देशः कः? गतवती बालिका अस्ति इति वदामः। इदानीं भवत्याः वाक्यं यदस्ति, बालकः पाठशालां गच्छन् गायति इति भवत्याः वाक्यम् अस्ति। तत्र किं वक्तव्यं?
पाठशालां गच्छन् बालकः गायति इति वक्तव्यम्। अवगतम्? पाठशालां गच्छन् बालकः गायति। एतावत्पर्यन्तं सर्वे आर् यु फालोयिङ्ग् मी? आम् आम् अथवा न? आम् आम् पाठशालां गच्छन् बालकः गायति इति अस्ति। इदानीं गच्छन् इति अस्ति। गच्छन् इति अहं किम् उक्तवान्? विशेषणम् इति उक्तवान्। विशेषणं कस्य विशेषणं? बालकः इति अस्ति किल, तस्य विशेषणं। वयं विशेषणविशेषभावं पठितवन्तः। तत्र किं पठितवन्तः? विशेषं यदस्ति तदनुगुणं विशेषणस्यापि लिङ्गं विभक्तिः वचनं च समानं भवति इति। सो बालकः इति अस्ति, तत्र किं लिङ्गं? प्रथम पुल्लिङ्गं। तदर्थमेव गच्छन् इति पुल्लिङ्गे अस्ति। बालकः इति का विभक्तिः? प्रथमा विभक्ति। गच्छन् इति प्रथमा विभक्तौ अस्ति। बालकः इति किं वचनम्? एकवचनम्। एकवचनं। गच्छन् इति एकवचनं। इदानीं भवती उक्तवती गच्छति इति तत्र सप्तमी एकवचनरूपम् अस्ति किल, तदा कदा गच्छति? यदा बालके इति सप्तमी विभक्ति भवति तदा गच्छति भवति। अवगतम्? अवगच्छति वा? उदाहरणं भवत्याः पुत्रः अस्ति वा? पुत्रस्य नाम किं? चरणः। चरणः इदानीं कालेज् वा अथवा कार्यं करोति वा? शालायाम् अस्ति वा? पाठशालां दशमवर्गे पठति। अस्तु, इतोपि सः शालायाम् अस्ति। अस्तु, तर्हि चरणः गच्छति। तत्र पाठशालां गच्छति चरणः। बालकः इत्येव स्वीकुर्मः। अत्र पाठशालां गच्छन् बालकः गायति, सः चरणः गायति। इदानीं गच्छति इति वयं तत्र सप्तमी विभक्तिरूपं वक्तुम् इच्छामः। कदा? यदा पाठशालां गच्छति बालके, that the one who is going in him इति अर्थः। पाठशालां गच्छति बालके शीतल भगिन्याः प्रीतिः अस्ति वदामः। अथवा पाठशालां तत्र गच्छति बालके शीतल भगिन्याः प्रीतिः अस्ति तथा। अवगतं? तदा तु वयं जानीमः गच्छति and बालके they go together। तत्र गच्छति इति अपरं क्रियापदं, तद् भिन्नं। तत्र तु गच्छति इति सप्तमी विभक्ति षत्वन्तरूपं, तद् बालके तेन सह गच्छति। इत्युक्ते गच्छति इत्युक्ते तत्र समन्वयः तयोः इति अर्थः। अवगतम्? अवगतं महोदय। So गच्छन् बालकः, they are together like a couple. You can't differentiate. इत्युक्ते बालकः यथा तस्य रूपं भवति पदस्य, तथा गच्छन् तस्यापि रूपं परिवर्तते। अवगतम्? अवगतं महोदय। महोदय, एकः प्रश्नः। यदि बालिका अस्ति चेत् गच्छन् बालिका न उचितं वा? You have now, it's only 11:21 in California. You have gone into 11:25 already. Hold on. अस्तु, सो तर्हि अवगतवन्तः किल? सो एवं गच्छन्, पठन्, पिबन् एवं एकवचने भवति, तदेव रूपाणि भवन्ति। रूपाणि भवन्तः पठन्ति। लिङ्गं न विशेषमस्ति तत्। गच्छन्, पठन् तद् पुल्लिङ्गे भवति। तावत् पुल्लिङ्गे भवति। पुल्लिङ्गे एव। उदाहरणं गोविन्दः तु अहं गच्छन् आसम् तदा ज्योति माम् आहूतवती, तदा तु अहं गच्छन् इति वदामि। परन्तु भवत्यः अन्यत् किमपि वदन्ति, तदेव इदानीं पठामि। तत् किं वदन्ति भवत्यः इत्युक्ते गच्छन्ति इति वदन्ति भवत्यः। सो गच्छन् इति पुल्लिङ्गे, गच्छन्ति इति स्त्रीलिङ्गे। रूपं कथं जानीमः? पुल्लिङ्गरूपं तु बहु सुलभम्। All you have to do is
तत्र वर्तमानकाले इत्युक्ते पठति इति वर्तमानकालः। तस्य बहुवचनरूपं किम्? पठन्ति। पठन्ति। पठन्ति अस्ति किल, तत्र ति इति अस्ति किल, सेण्ड् इट् पैकिंग होम, किं भवति? पठन्। पठन् भवति। गच्छति बहुवचनरूपं किं? गच्छन्ति। गच्छन्ति। ति मास्तु, अवशिष्टं किं? गच्छन्। गच्छन्। अवगतं? धावन्ति, धावन्। तदेव पुल्लिङ्गे प्रथमा विभक्ति एकवचनान्तरूपं भवति। अस्तु वा? सो शत्रन्तरूपाणि कथं वयं जानीमः? सामान्यतया एतदेव पैटर्न। कुत्रचित् भेदः भवति। यथा अहम् उक्तवान्, ददाति इति क्रियापदं, ददाति, तत्रापि समानमेव। सो तत्र किम् अस्ति? ददाति, बहुवचने किं भवति? ददति इति भवति। तत्र तु यदि इ गच्छति तत्र ददति इति भवति तत्र। अस्तु वा? तत्र किञ्चित् भेदः। ददत् स्त्रीलिङ्गे ददति अस्ति वा? न, होल्ड्। इदानीं तु पुल्लिङ्गे, प्रथमं तु पुल्लिङ्गविषयं, परन्तु नो अबौट् पुल्लिङ्गं प्रथमम्, अनन्तरं स्त्रीलिङ्गं प्रति गच्छामः। सो अवगतवन्तः वा? शार्ट्कट् पुल्लिङ्गविषये। वर्तमानकालस्य क्रियापदस्य बहुवचनरूपं स्वीकुर्वन्तु। तत्र ति इति अस्ति किल, तद् निष्कासयन्तु। अवशिष्टं यद् भवति तदेव पुल्लिङ्गे प्रथमा विभक्ति एकवचने रूपं भवति। अवगतं? पठति, पठन्ति, ति रिमूव् कुर्मः, पठन् भवति। पठन् इत्येव तत्र शत्रन्तरूपस्य पुल्लिङ्गे प्रथमा विभक्ति एकवचनान्तरूपम्। अस्तु? अस्तु। इदानीं स्त्रीलिङ्गविषयः। स्त्रीलिङ्गविषयः किञ्चित् तत्र अस्ति। तत्र किं करणीयमस्ति इत्युक्ते, तत्र अत्रापि बहु सुलभमेव। आल् यु टु डु इस् पठति, पठन्ति अस्ति किल, बहुवचनरूपं पठन्तः। आल् यु टु डु जस्ट् पठन्ति करणीयम्। इत्युक्ते पठन्ति इति इ अस्ति, मेक् इट् इ तावदेव। गच्छन्ति तथा सामान्यतया। कुत्र सामान्यतया इत्युक्ते कुत्र? तन्निमित्तं किं करणीयम् इत्युक्ते, पठति अस्ति किल, ति इति अस्ति किल, ति पूर्वं किम् अक्षरम् अस्ति? पठति अस्ति। नकारः। भगिनी, पठति अ इति अस्ति। किमर्थं? पकारः अकारः, ठकारः अकारः, तकारः इकारः, एवं षडक्षराणि सन्ति। ति पूर्वम् इत्युक्ते तकारात् पूर्वं किमस्ति? अकारः अस्ति। तथा अकारः भवति सर्वत्र। पठति, गच्छति, पश्यति, पिबति, अत्र सर्वत्र। आल् यु टु डु इस्, तस्य बहुवचनरूपम् अस्ति किल, तत्र इ इति भवति किल, तत्र इ कुर्वन्तु। पठति अस्ति, तदर्थमेव पठन्ति, पठन्ति इति बहुवचने इ कुर्वन्ति चेत् पठन्ति इति भवति। गच्छति, गच्छन्ति, गच्छन्ति, पश्यति, पश्यन्ति, पश्यन्ति, पिबति, पिबन्ति, पिबन्ति इति भवति। अस्तु वा? अस्ति चेत्। नास्ति, अन्यत् किमपि अस्ति? ददाति, ददाति मास्तु, ददाति भिन्नं। तत्र एतत् नास्ति। करोति उदाहरणं, ओ अस्ति, किं कुर्मः? तथा भवति चेत् तत्र किञ्चित् तत्र न इति न भवति। उदाहरणं करोति अस्ति, करोति अस्ति किल, रूपं किं? कुर्वन्ति इति भवति। तत्र न रिमूव्, न कुर्वती इति भवति। अस्तु वा? सो बेसिकली if it is, there is no a before ti in the ekavachananta rupam, all you have to do is
in that particular a अस्ति चेत् very सुलभं ईति भवति तावदेव. If a नास्ति आ इति नास्ति अन्यत् अन्यः स्वरः अस्ति तर्हि वयं किं कुर्मः तत्रापि इ इत्येव कुर्मः परन्तु द सेकेंड स्टेप न अपि ततः रिमूव् कुर्मः कुर्वन्ति अनन्तरं न रिमूव् कुर्मः कुर्वति इति अस्तु वा. So शक्नोति शक्नोति पुल्लिङ्गं अस्ति शक्नुवन् शक्नुवन्ति इति अस्ति किल पश्यतु शक्नुवन्ति इति अस्ति शक्नुवन्ति पुल्लिङ्गे शक्नुवन् बहु सुलभम् अस्तु वा. स्त्रीलिङ्गे you have to first make it e first शक्नुवन्ति इति कुर्वन्तु. It is incomplete, not yet complete. Anantaram, since shaknoti o asti kila, then you have to remove the nakara also. Shaknuvati iti bhavati. Avagatam? Idayam kim kurmaha? Kriyapada koshtakam svikurmaha. Shighram. Yatra yatra ti purvam anasti tatra pullinge kim bhavati strilinge bhavati. Kim bhavati vadantu. Shighram. Samaya nasti. Nimishadvayam asti. पठति अग्रे अग्रे स्वीकरोति स्वीकरोति किं भवति स्वीकरोति पुल्लिङ्गे स्वीकुर्वन् स्त्रीलिङ्गे स्वीकुर्वति स्वीकुर्वति उत्तमम् अग्रे अग्रे शृणोति ज्योति शृणोति पुल्लिङ्गे शृण्वन् शृण्वति स्त्रीलिङ्गे शृण्वति वैद्या भगिनी गृह्णाति गृह्णाति गृह्णन् पुल्लिङ्गरूपं गृह्णोति गृह्णति तत्र गृह्णाति गृह्णन्ति गृह्णन्ति किल गृह्णन् गृह्णति गृह्णति. सरोजा भगिनी तत्र ददाति ददाति पुल्लिङ्गे ददत् ददत् किमर्थमित्युक्ते तत्र रूपं किं भवति बहुवचने ददाति ददति इत्येव रूपं. बालकः ददति बालकः ददाति बालकाः ददति इति भवति ददति इति. सो ददति इति अस्ति रूपं तत्र बहुवचनान्तरूपं तत्र किं भवति ददत् एव गच्छति ति न गच्छति ई गच्छति ददत् इति भवति. अनन्तरं स्त्रीलिङ्गे ददति इति भवति. किमर्थमित्युक्ते नकारः एव नास्ति तदर्थमेव तद् ददति ददत् अथवा ददति इति भवति. अवगतम्? ददति अस्ति. सो तर्हि भवन्तः किं कुर्वन्तु अस्मिन् सप्ताहे इदानीं यथा शक्नोति शृणोति करोति स्वीकरोति ददाति गृह्णाति तथा रोदिति रुदन् रुदति रुदति सत्य सत्य. सो तादृश यत्र ति पूर्वम् आ नास्ति तादृश दशक्रियापदानि भवन्तः तद् कुर्वन्तु. कृत्वा भवन्तः प्रायः जानन्ति तत्र एवं किमस्ति एकक्षणम्. सो भवन्तः प्रायः एतत् जानीयुः. उत्तम टूल भवेत् एतद् भवतां कृते अपि अत्र योजयामि. भवन्तः कृपया अष्टाध्यायी.com इति ASHTADHYAYI अष्टाध्यायी.com इति. सो तत्र भिन्नपाठाः सन्ति. सूत्रपाठः, you have to go to the specific one.
सो क्रियापदविषये धातुपाठः तत्र गत्वा even if you just type the initial thing either in English or some Devanagari, doesn't matter. Tata kadachid, I mean, of course, you need to know kim select karani ityadikam. Parantu with some initial practice, bhavantah jananti. Tatra gatva रूपाणि ज्ञातुं शक्नुवन्ति सुलभं भवति अस्तु वा तर्हि कोऽपि प्रश्नः कस्यापि महोदय गृहपाठस्य विषये प्रश्नः अस्ति मम। वदामि सो गृहपाठस्य विषये प्रथमगृहपाठः भवति तत्र क्रियापदकोष्ठकं स्वीकृत्य तत्र कर्तरीप्रयोगे कर्मणि स्लैश भावे प्रयोगे च वाक्यानि वदन्तु तत्र लिखन्तु इति नास्ति वदन्तु जस्ट इट टेक्स लिटिल लेस टाइम तत्र तावान् समयः न आवश्यकः तत्र क्रियापदकोष्ठकं पश्यन्तु पश्यन्तः वाक्यानि वदन्तु एकवचने बहुवचने प्रयोगपरिवर्तनं कुर्वन्तु अस्तु वा शिक्षा पुस्तके तत् स्त्रीलिङ्गः तत् कदा आगच्छति तत् पठतु आगच्छति अग्रे आगच्छति अग्रे आगच्छति ओके परन्तु यू डोंट हैव टू गो द्वितीयपाठे आगच्छति भगिनि एकक्षणं होड प्रथमं गृहपाठविषये एकमेकं स्वीकुर्मः प्रथमं किमस्ति प्रथमं गृहपाठः कः क्रियापदकोष्ठकं स्वीकुर्मः क्रियापदकोष्ठके कालं 1 तत्र यानि क्रियापदानि सन्ति वर्तमानकाले तत्र कर्तरीप्रयोगे एकं वाक्यं वदामः प्रयोगपरिवर्तनं कुर्मः एकवचने अस्तु वा अनन्तरं पुनः कर्तरीप्रयोगे बहुवचने तत्र वचनपरिवर्तनं कुर्मः तस्य अनन्तरं प्रयोगपरिवर्तनं कुर्मः अस्तु वा एकवचने एकं वाक्यं प्रयोगपरिवर्तनम् एकवचने यद् वाक्यमस्ति कर्तरीप्रयोगे तस्य वचनपरिवर्तनम् इत्युक्ते बहुवचने वाक्यं भवतु तस्य प्रयोगपरिवर्तनं तो आहत्य भवन्तः एकरीत्या तत्र एकवचने कर्तरीप्रयोगे एकवचने प्रयोगपरिवर्तनं कृत्वा बहुवचने तदेव वाक्यं पुनः प्रयोगपरिवर्तनम् एवं वाक्यचतुष्टयं तथा सर्वेषां क्रियापदानां कुर्वन्तु तावन् समयः न भवति तत्र उदाहरणम् इदानीं भवन्तः जानन्ति बालकः पुस्तकं पठति बालकेन पुस्तकं पठ्यते बालकाः पुस्तकं पठन्ति बालकैः पुस्तकं पठ्यते तावदेव अस्तु वा तेन किं जातं प्रायः हाफ ए मिनिट तावदेव मीन् सत्यम् अहं जानामि शीघ्रं भवति तत्र अहं यदि न जानामि तर्हि समयः अधिकः भवति एवं चिन्तयामः यू मे टेक मे बी 2 minutes पर क्रियापदमिति चिन्तयन्तु तथा 10 वा 20 वा क्रियापदानि तथा कुर्वन्तु पर्याप्तम् अस्तु वा तत्र क्रमशः एव गन्तव्यमिति नास्ति भवन्तः यत् क्रियापदम् इच्छन्ति तत् परन्तु फ्रॉम द पेज 1 पेज 5 and 6 of the handout तद् प्रथमगृहपाठः द्वितीयगृहपाठः भवति पुनः सेम क्रियापदानि तत्र किं कुर्मः वयं तत्र पुल्लिङ्गे स्त्रीलिङ्गे च शत्रन्तरूपं योजयित्वा वयं वदामः यथा बालकः गायति बालकः पठति बालकः गायन् पठति उदाहरणं तदेव बालिका गायति बालिका पठति बालिका किं गायति गायन्ती गायन्ती पठति अस्तु वा अवगतं सो पुल्लिङ्गे स्त्रीलिङ्गे तत् कुर्वन्तु अस्तु वा तद् गृहपाठद्वयं सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् ओम शांति शांति शांति।